श्रीमान वेंकटनाथार्य कवितार्किक केसरी वेदांताचार्य वर्यो मे सन्निधत्तां सदा हृदिं स्वादयन्निह सर्वेषां त्रय्यन्तार्तं सुदुग्रहं स्तोत्रयामास योगीन्द्र तं वन्दे यामुनाग्वयम् स्वादयन्निह सर्वेषां त्रय्यन्तार्तं सुदुर्ग्रहं स्तोत्रयामास योगीन्द्रत्तं वन्दे यामुनाग्वयम् नमो नमो यामुनाय यामुनाय नमो नमः नमो नमो यामुनाय यामुनाय नमो नमः नमो चिन्त्याद्भुताक्लिष्टज्ञानवैराग्यराशये नाथाय मुनये अगाध भगवद्भक्ति सिंधवे तस्मै नमो मधुजिदंग्रि सरोज तत्वज्ञानानुराग महिमातिशयांत सीमने नाथाय नाथ मुनये त्र परत्र चापि नित्यं यदीय चरणौ शरणं मदीयं भूयो नमो परिमिताच्युत भक्ति तत्व ज्ञानामृताब्धि परिवाग शुभैर्वचोभिः लोके वतीर्ण परमार्थ समग्र भक्ति योगाय नाथ मुनये यमिनां वराय तत्वेन यश्चिदचिदीश्वर तत्वस्वभाव भोगापवर्ग तदुपाय गतिरुदारः संदर्शयन् निरमिमीत पुराणरत्नं तस्मै नमो मुनिवराय पराशराय मातापिता युवतयस्तनया विभूतिः सर्वं यदेव नियमेन मदन्वयानां आद्यस्य नक्कुलपतेर्वकुलाभिरामं श्रीमत्तदङ्ग्रियुगलं प्रणमामि मूर्ध्ना यन्मूर्ध्नि मे श्रुतिशिरस्सु च भाति यस्मिन् अस्मन्मनोरथपतः सकलः समेति स्तोष्यामि नक्कुलधनं कुलदैवतं तत् पादारविन्दमरविन्दविलोचनस्य तत्त्वेन यस्य महिमार्णवशीकराणुः शक्यो न मातुमपि सर्वपितामहाद्यैः कर्तुं तदीयमहिमस्तुतिमुद्यताय मज्ञं नमोऽस्तु कवये निरपत्रपाय यद्वा श्रमावधीयतामति वाप्यशक्तः स्तौम्येवमेव खलु तेऽपि सदा स्तुवन्तः वेदाश्चतुर्मुखमुखाश्च महार्णवान्तः कोमज्जतोरनुकूलाचलयोर्विशेषः किं चैष शक्त्यतिशयेन न तेऽनुकम्प्यः स्तोतापि तु स्तुतिकृतेन परिश्रमेण तत्र श्रमस्तु सुलभो मम मन्दबुद्धेः इत्युद्यमोऽयमुचितो मम चाब्जनेत्र नावेक्षसे यदि ततो भुवनान्यमूनि नालं प्रभो भवितुमेव कुतः प्रवृत्तिः एवं निसर्गसुहृदि त्वयि सर्वजन्तोः स्वामिन्न चित्रमिदमाश्रितवत्सलत्वं स्वाभाविकानवधिकातिशयेश्चित्रत्वं नारायण त्वयि न मृष्यति वैदिकः ब्रह्मा शिवशतमकः परमस्वराडिति एतेऽपि यस्य महिमार्णव विप्रुषस्ते कष्ट्रीश्रियः परमसत्त्वसमाश्रयः कः कपुण्डरीकनयन पुरुषोत्तमः कः कस्यायुतायुतशतैककलांशकांशे विश्वं विचित्रचिदचित् प्रविभागवृत्तं वेदापहारगुरुपादकदैत्यपीडाद्यापद्विमोचनमघिट्टफलप्रदानैः कोऽन्यप्रजापशुपति परिपातिकस्य पादोदकेन स शिव स्वशिरोद्धृतेन कस्योदरे अरविरिञ्चमुखप्रपञ्चः को रक्षति मम जनिष्ठचकस्य नाभेः क्रान्त्वा निगीर्य पुनरुद्घिरति त्वधन्यः कक्खेन वैष परवानिति शक्यशङ्कः
त्वां शीलरूपचरितैः परमप्रकृष्टसत्त्वेन सात्विकतया प्रबलैश्च शास्त्रैः प्रख्यातदैव परमार्थविदां मतैश्च नैवासुरप्रकृतयः प्रभवन्ति बोद्धुम् उल्लङ्घित त्रिविधसीमसमातिशायि सम्भावनं तव परिभ्रडिमस्वभावं मायाबलेन भवतापि निगूह्यमानं पश्यन्ति केचिदनिशं त्वदनन्यभावाः यदण्डमण्डान्तरगोचरं च यत् दशोत्तराण्यावरणानि यानि च गुणाप्रधानं पुरुषपरं पदं परात्परं ब्रह्म च ते विभूतयः वशीवदान्यो गुणवान् ऋजुशुचिः मृदुर्दयालुर्मधुरस्थिरसमः कृतीकृतज्ञस्त्वमसि स्वभावतः समस्तकल्याणगुणामृतोदधिः उपर्युपर्यब्ज भुवोऽपि पुरुषान् प्रकल्प्यते ये शतमित्यनुक्रमात् गिरस्वदेकैकगुणावदीप्सया सदा स्थितानोऽध्यमतोऽतिशेरते त्वदाश्रितानां जगदुद्भवस्थिति प्रणाश संसारविमोचनादयः भवन्ति लीला विदयश्च वैदिकाः त्वदीयगम्भीरमनोऽनुसारिणः नमो नमो वाङ्मनसादिभूमये नमो नमो वाङ्मनसैकभूमये नमो नमो नन्तमहाविभूतये नमो नमो नन्तदैकसिन्धवे न धर्मनिष्ठोऽस्मि न चात्मवेदि न भक्तिमान् त्वच्चरणारविन्दे अकिञ्चनोन् अन्यग अनन्यगतिशरण्ये त्वत्पादमूलं शरणं प्रपद्ये न निन्दितं कर्म तदस्ति लोके सहस्रशोयन्न मया व्यधायी सोऽहं विपाकावसरे मुकुन्द क्रन्धामि सम्प्रत्यगतिस्तवाग्रे निमज्जतोऽनन्तभवार्णवान्तः चिराय मे कूलमिवासि लब्धः त्वयापि लब्धं भगवन्निधानीम् अनुत्तमं पात्रमिदं दयायाः अभूतपूर्वं मम भावि किं वा सर्वं सखे मे सगजं हि दुःखं किं तु त्वदग्रे शरणागतानां पराभवो नाथ न तेऽनुरूपः निरासकस्यापि न तावदुत्सहे महेशः त्वं तव पादपङ्कजं वृषा निरस्तोऽपि शिशुस्तनन्दयः न जातु मातुश्चरणौ जिहासति तवामृतस्यन्दिनिपादपङ्कजे निवेशितात्मा कथमन्यदिच्छति स्थितेरविन्दे मकरन्दनिर्भरे मधुव्रतो नेक्षुरकं हि वीक्षते त्वदङ्घ्रिमुद्दिश्य कदापि केनचित् यथा तथा वापि सकृत्कृतोऽञ्जलिः तदैव मृष्णात्यशुभान्यशेषतः शुभानि पुष्णाति न जातु हीयते उदीर्णसंसारदवाशुशुक्षनिं क्षणेन निर्वाप्य परां च निर्वृतिं प्रयच्छति त्वच्चरणारुणाम्बुजद्वयानुराघामृतसिन्धुशीकरः विलासविक्रान्तपरावरालयं नमस्यधार्तिक्षपने कृतक्षणं धनं मदीयं तव पादपङ्कजं कदा नु साक्षात् करवाणि चक्षुषां कदा पुनः शङ्करताङ्गकल्पकध्वजारविन्दाङ्कुशवज्रलाञ्छनं त्रिविक्रमत्तच्छरणाम्बुजद्वयं मदीयमूर्धानमलङ्करिष्यति विराजमानोज्ज्वलपीतवाससं स्मितादशीसूनसमामलच्छविं निमग्ननाभिं तनुमध्यमुन्नतं विशालवक्षस्थलशोभिलक्षणं चकासतं जाकिनकर्कशैशुभैः चतुर्भिराजानुविलम्बिभुर्भुजैः प्रियावतं सोत्पलकर्णभूषणस्लतालका काबन्धविमर्दशंसिभिः उदग्रपीनां सविलम्बिकुण्डला
उदग्रपीनां सविलम्बिकुण्डल अल अलकावली बन्धुरकम्बुकन्दरं मुखश्रिया न्यकृतपूर्णनिर्मलामृतां शुबिम्भाम्बुरुहोज्ज्वलश्रियं प्रबुद्धमुग्धाम्बुजचारुलोचनं सविभ्रमभ्रूलत मुज्ज्वलादरं शुचिस्मितं कोमलगण्डमुन्नसं ललाटपर्यन्तविलम्बितालकम् स्फुरत्किरीटाङ्गदहारकण्टिकामनीन्द्रकाञ्चीगुणनूपुरादिभिः रताङ्गशङ्काशिगदादनुर्वरैः लसत्तुलस्या वनमालयोज्ज्वलं चकर्तयस्या भवनं भुजान्तरं तव प्रियं दामयदीयजन्मभूः जगत्समस्तं यदपाङ्गसंस्थयं यदर्थमं भोधिरमन्त्यबन्धि च स्ववैश्वरूप्येन सदानुभूतयापि अपूर्ववद् विस्मयमादधानया गुणेन रूपेण विलासचेष्टितैः सदा तवैवोचितया तव श्रियां तया सकासीनमनन्तभोगिनी प्रकृष्टविज्ञानबलैकधामनी फनामनिव्रातमयूकमण्डलप्रकाशमानोदर दिव्यधामनी निवासशय्या सनपादुकांशुकोपधानवर्षातपवारणादिभिः शरीरभेदैस्तव शेषतां गतैः यतोचितं शेष इतीरिते जनैः दासस्सखा वाहनमासनं द्वजः यस्ते वितानं व्यजनं त्रयीमयः उपस्थितं तेन पुरोगरुत्मता त्वदङ्घ्रिसंवर्धकिनाङ्कशोभिना त्वदीयभुक्तोञ्चितशेषभोजिना त्वया निसृष्टात्मभरेण यद्यता प्रियेण सेनापतिना न्यभेदि तत् तथानुजानन्तमुदारवीक्षणैः अथा किल क्लेशमलैः स्वभावतः त्वदानुकूल्यैः करसैस्तवोचितैः गृहीततत्तत्परिचारसाधनैः निषेव्यमानं सचिवैर्यतोचितम् अपूर्वनानारसभावनिर्भरप्रबुद्धया मुग्धविदग्धलीलया क्षणानुवत्क्षिप्तपरादिकालया प्रघर्षयन्तं महिषीं महाभुजम् अचिन्त्यदिव्याद्भुतनित्ययौवनस्वभावलावण्यमयामृतोदधिं श्रियश्रियं भक्तजनैकजीवितं समर्थमापत्सकमर्तिकल्पकम् भवन्तमेवानुचरन् निरन्तरं प्रशान्तनिशशे निशशेषमनोरथान्तरः कदाहमैकान्तिकनित्यकिङ्करः प्रहर्षयिष्यामि सनातजीवितः दिगशुचिम् अविनीतं निर्दयं मामलज्जं परमपुरुषयोगं योगिवर्याग्रगण्यैः विधिशिवसनकाध्यैर्ध्यातुमत्यन्तधूरं तव परिजनभावं कामये कामवृत्तः अपराधसहस्रभाजनं पतितं भीमभवार्णवोदरे अगतिं शरणागतं हरे कृपया केवलमात्मसात्कुरु अविवेकघनान्धदिन्मुखे बहुधा सन्ततदुःखवर्षिणी भगवन् भव दुर्दिने पतः स्खलितं मामवलोकयाच्युतेन मृषा परमार्थमेव मे शृणु विज्ञापनमेकमग्रतः यदि मे न दयिष्यसे ततः दयनीयस्तव नाथ दुर्लभः तदहं त्वद्रुतेन तनातवान् मद्रुते त्वं दयनीयवान्न च विधिनिर्मितमेतमन्वयं भगवन् पालय मास्मजीयापः वपुरादिषु योऽपि कोऽपि वा गुणतोषानीयता तथा विदः तदयं तव पादपद्मयोः अहमद्यैव मया समर्पितः मम नाथ यदस्ति योऽस्म्यहं सकलं तद्धि तवैव माधव नियतस्वमिति प्रबुद्धदीः अथवा किं नु समर्पयामि ते अवबोधितवानि मां यथा मयि नित्यां भवदीयतां स्वयं कृपयैवमनन्यभोग्यतां भगवन् भक्तिमपि प्रयच्छ मे तव दाससुखैकसङ्गिनां भवनेष्वस्वपि कीटजन्म मे इतरावसतेषु मास्मभूत् अपि मे जन्म चतुर्मुखात्मना
सकृत्वदाकार विलोकनाशया त्रिणीकृतानुत्तम भक्ति मुक्तिभिः महात्मभिर्मामवलोक्यतां नय क्षणेऽपि ते यद्विरहोति दुत्साहम्। न देहं न प्राणान् न च सुखमशेषाभिलषितम् न चात्मानं नान्यत् किमपि तव शेषत्व विभवात् बहिर्भूतं नाथ क्षणमपि सखे यातु शददा विनाशं तत्सत्यं मधुमत न विज्ञापनमिदम्। दुरन्तस्यानाधेरपरिहरणीयस्य महतः निहीनाचारोऽहं नृपशुरशुभस्यास्पदमपि तया सिन्धो बन्धो निरवधिकवात्सल्यजलदे तव स्मारं स्मारं गुणगणमिति मितीच्छामि गतभिः। अनिच्छन्नप्येवं यदि पुनरितीच्छन्निव रजस्तमश्चन्नश्चद्मस्तुतिवचनभङ्गीमरचयं तथापीतं रूपं वचनमवलभ्यापि कृपया त्वमेवैवं भूतं धरणिधर मे शिक्षय मनः। पितात्मं मातात्मं दयित दयित तनयस्त्वं प्रियसुहृत् त्वमेव त्वं मित्रं गुरुरसि गतिश्चासि गज्जगतां त्वदीयस्त्वद्भृत्यस्तव परिजनस्त्वद्गतिरहं प्रपन्नश्चैवं सत्यहमपि तवैवास्मि हि वरः। जनित्वाहं वंशे महति जगति ख्यातयशसां श्चीनां युक्तानां गुणपुरुषतत्त्वस्थितिविदां निसर्गादेव तच्चरणकमलैकान्तमनसाम् अधोदपापात्मा शरणद निमज्जामि तमसि। अमर्यादक्षुद्रश्छल छलमतिरसूयाप्रसवभूः कृतघ्नो दुर्माणी स्मरपरवशो वच्छनपरः। ऋशंसपापिष्टः कथमहमितो दुःखजलदेः अपराधुति दुत्तीर्णस्तव परिचरेयं चरणयोः। रघुवर यद् यदभूस्त्वं तादृशो वायसस्य प्रणत इति दयालुर्यच्चैद्यस्य कृष्ण। प्रतिभवमपरार्ध मुग्धसायुज्यदो भूः वद किमपदमागस्तस्य तेऽस्ति क्षमायाः। ननु प्रपन्नसकृदेव नाथ तवाहमस्मीति च याचमानः। तवानुकम्प्य स्मरत प्रतिज्ञां मदेकवर्जं किमिदं व्रतं ते अकृत्रिमत्वच्चरणारविन्दप्रेमप्रकर्षावधिमात्मवन्तं। पितामहं नाथमुनिं विलोक्य प्रसीदमद्वृत्तमचिन्तयित्वा अकृत्रिमत्वच्चरणारविन्दप्रेमप्रकर्षावधिमात्मवन्तं। पितामहं नाथमुनिं विलोक्य प्रसीदमद्वृत्तमचिन्तयित्वा यत्पदाम्बोरुहध्यानविद्वस्ताशेषकल्मषः वस्तुतामुपयातोऽहं यामुनेयं नमामि तं। यत्पदाम्बोरुहध्यानविद्वस्ताशेषकल्मषः वस्तुतामुपयातोऽहं यामुनेयं नमामि तं। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।